क्लेशवदुक्तम् प्रसंख्याने प्रसंख्याने अप्य अप्य कुसीदस्य कुसीदस्य सर्वथा सर्वथा विवेकख्यातेः विवेकख्यातेः धर्ममेघ धर्ममेघ समाधिः समाधिः तत तत क्लेशकर्म निवृत्तिः निवृत्तिः तदा तदा सर्वावरण सर्वावरण मलापेतस्य मलापेतस्य ज्ञानस्य ज्ञानस्य आनन्त्यात् आनन्त्यात् ज्ञेयमल्पम् ज्ञेयमल्पम् तत तत कृतार्थानां कृतार्थानां परिणामक्रम समाप्ते समाप्ते गुणानां गुणानां क्षणं क्षणं प्रतियोगी प्रतियोगी परिणामापरान्त परिणामापरान्त निर्ग्राह्य निर्ग्राह्य क्रमः क्रमः पुरुषार्थ पुरुषार्थ शून्यानां शून्यानां गुणानां गुणानां प्रतिप्रसव प्रतिप्रसव कैवल्यम् कैवल्यम् स्वरूप स्वरूप प्रतिष्ठावा प्रतिष्ठावा चितिशक्तिरिति।